श्रीमद्भगवद्गीते ओन्बदामध्यायं राजविद्या राजगुह्ययोगं श्रीभगवानुवाचा इम् इदं तु ते गुह्यतमं प्रवच्यां यनसूयवे ज्ञानं विज्ञानसहितं यत् ज्ञात्वा मोक्षसे शुभात् राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावाकम प्रत्यक्षावगमं धर्म्यं सुखं कर्तुमव्ययम् पुरुषा धर्मस्यास्य परन्तम् अप्राप्य मां निवर्तन्ते मृत्युसंसारपद्मिनि मया तदमितं सर्वं जगदौ व्यक्तमूर्तिना मत्स्तानि सर्वभूतानि न चाहं तेष्वस्थितः न च मत्स्तानि भूतानि पच्य मे योगमैश्वरं भूतभृन्न च भूतस्थो ममात्मा भूतभावनः यदा का नित्यं वायुक्सर्व को म ततासर वानी बूथानी मस्तानी त्युपधारयन सर्वबूथानी कौन ते है प्रकृतिम्यां तिमामी काम कल्पच्छे पुनस्थानी कल्पादो विश्रुजम्यहम् प्रकृतिम्स्वामः वश्चक्यः विश्रुजामी पुनः पुनः कं बूदक्काममिमं कृत्स्नः मावचं प्रकृतिर्वचाद नचमां तानी कर्मानी निबद्धन्ति तनं चयन उदासी नवद septem diye şükür मया त्ये प्रकृतिः सूयते सचराचरं हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मा मा मोगा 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 मा मां मूढा मानुषीं तनुमाश्रितं परं भावमजानन्तो मम भूतमहेश्वरं मोघासा मोघकर्माणो मोघज्ञानाभिषेतसः राक्षसी माशुरीं चैव प्रकृतिं मोहिनीं श्रिताग महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिता भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमौलं सततं कीर्तयन्तो मा

वेद्यं पवित्रमोङ्कार ऋक्साम यजुरेव च कतिर्भर्था प्रभुक्षाची निवासचरणं सुहर्तु प्रभवप्रलयस्थानं निधानं बीजमौल्यं तवां यहमहं वर्षं निकृग्णां युत्सृजामि च चैव मृत्युच्च सदसच्छागमर्जुन त्रैविद्या मां सोमं बाद वाग्बुधबाभायज्ञे दृष्ट्वा स्वर्गतिं प्रार्थयन्ति ते पुण्यमासाद्य सुरेन्द्रलोगं नर्च्नन्ति दिव्यान् दिवि देवमोहान् ते तं भुक्त्वा स्वर्गलोगं विचालं क्षीणे पुण्येमद्योगं पिचन्ति एवं त्रयीधर्ममनुप्रपन्ना कथा गतं काम कामा लभन्ते अनन्या चिन्तयन्तो मां यजनात् परिविभासते तेषां नित्याभियुक्तानां योगक्षेमं वहां यगं येऽपिन्यदेवता भक्ता यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्ते ये यजन्त्यविधिपूर्वकम् अहं ये सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामपि जानन्ति तत्त्वेना तत्

సుభాసుం మోచు కర్మబంధం సంన్యాసయోగయుమా విముఖా సమూహం సర్వూతిషు నమి ఏ భ మా ये भजन्ति तु मां भक्त्या महिते तेषु साप्यकम् अभिषेक् सुदुराचारो भजते मां मां नन्यपाक् साधुरेव समन्तौ यक् सम्यक् व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा स शान्तिं निगच्छति कौन्तेयप्रतिजानी हीनमे बत्र नक्ष्यते मिबाथव्यश्रिते ये शुक् नय स्त्रि वैश्याता सूत्रस्ते यी पर किं पुनर्ब्राह्मणा पुण्या भक्ता रा दर्शय तथा असुख लोक मीम प्राप्य भजस्व मं मत भक् मध्याची मा नमस्कुरुरो मा वैश्यसी युक्त मात्मरा नी श्रीमद्भगवदीता शूपनिष्ठ सुब्रह्म विद्या यं योगशास्त्री श्रीकृष्णार्जुनसंवादे राजविद्या राजगुखे योगो नम नवमोऽध्यायः